शुभ संध्या, अहम डॉक्टर रविंद्र शतपथि भुवनेश्वरात्। सत्यमेव जायते नानृतम् इति अस्य उपरि किञ्चित् वक्तुकामः अस्मि। सत्येन धार्यते पृथिवी, भानुः सत्येन दीप्यते, सत्येन वाति वायुश्च, सत्ये सर्वं प्रतिष्ठितम्, सत्यं सर्वजगत्मूलं, जगदाधारकं परम्, सत्यात्नास्ति परं ज्योतिः, सत्यं धर्मस्य जीवितम्। सर्वेदाः सर्वाणि शास्त्राणि च सत्यस्य महिमानं चारुतया गायन्ति। कालः भारतवर्षे चतुर्युगैः विभज्यते। सत्यत्रेता द्वापरकलियुगः तस्य विभाविकरणं धर्म एव सत्यं। सत्ययुगे धर्मस्य पादचतुष्टयं, त्रेतायुगे त्रिपादधर्मः, द्वापरे द्विपादधर्मः, कलौ काले अस्मिन् धर्मः एकपादः इति पुराणेषु वर्ण्यते। धर्म एव सत्यम् इति वचनात् सत्यमेव एकचतुर्थंशत्वेन संसारे अधुना वर्तते। धर्मः धारयति प्रजाः इति प्रसिद्धवचनं रूपान्तरीकरणेन भवति। सत्यं धारयति प्रजाः वास्तवतः तेन एकभागेन धर्मेण सत्येन वा अस्य संसारस्य सकलव्यवस्थाः अनुष्ठीयते। लोके अस्मिन् जनानां राष्ट्राणां च मध्ये प्रतीतिः विश्वासः च वर्तते, ततः देशस्य राष्ट्राणां च परिचालना सम्भवति। सत्यं ततः उच्चस्थानीयं महनीयं चेति गृह्यते। सत्यं प्रशंस्य विद्वज्जनैः एवं कथितं, तत्सत्यमेव सर्ववचसां भूषणं, यथा कुलङ्गनानां भूषणं लज्जा। सन्नृतं सर्वशास्त्रार्थं निश्चितज्ञानशोभितं, भूषणं सर्ववचसां लज्जीव कुलयोषितम्। सत्यस्य महात्म्यम् इत्थमेव यत् सहस्राश्वमेधयज्ञैः सह अस्य साम्यं वर्तते। अपि च तेभ्यः यज्ञेभ्यः सत्यमेव स्थानविचारेण उत्कृष्टतरं, तच्चथा अश्वमेधसहस्रं च सत्यं च तुलयाधृतम्। अश्वमेधसहस्राद्धि सत्यमेव विशिष्यते, यज्ञैः विश्वं सुरक्षितं, धर्मेण विश्वं प्रतिपालितं, सत्येन विश्वं सञ्चालितं। विश्वरक्षार्थं सत्यस्य महिमा कीर्तनेन निम्नोक्तश्लोकः कथं मुखरः भवति अस्माभिः, स श्लोकः दर्शनीयः अनुशीलनीयः च। गोभीर्विप्रैश्च वेदैश्च सतीभिः सत्यवादिभिः अलोब्धैर्दानशूरैश्च सप्तभिर्धार्यते मयि। सत्येन महि रक्ष्यति, सत्यादेव सर्वसुखं सम्भवति। सत्येन हीना वसुन्धरा दुःखाय कल्प्यते। सुखार्थं सर्वभूतानां मतः सर्वप्रवृत्तयः, परन्तु संसारे एतत् विपरीतं दृश्यते। उक्तं च यच्चिन्तितं तदिह दुरतरं प्रयाति, यत्नेन सापि न कृतं,
तवीहाभ्युपैति प्रातर्भवामि वसुधाधिपचक्रवर्ती सोऽहं व्रजामि विपिने जटिले जटिलः तपस्वी। भाग्यं तु सर्पं करोति यत् मनसा न चिन्तितं तत् सम्भवति अपि च यत् कङ्क्षितं तत् न भवति। एतदेव सत्यं जन्ममरणादिकं सत्यं संसारस्य रात्रिः सत्यं तत्प्रियं वा प्रियं वा भवतु सत्यमिह संसारे सत्यमेव जयति सत्यमेव धर्मः। नास्ति सत्यसमधर्मः न सत्यात्विद्यते परम् नहीति प्रतरं किञ्चित् अनृतादिह विद्यते। सत्यमेव पवित्रतमेषु पवित्रतमः अथ स्वर्गसपानपङ्क्ति इदं सत्यं शास्त्रीषु निगदितमस्ति। सत्यं स्वर्गस्य सोपानम् परावारस्य नौरिव न पावनतमं किञ्चित् सत्यानध्यगमं क्वचित्। सनातनधर्मे सत्यस्य महिमा अधिकत्वेन विद्यते। सत्ययुक्तं कर्म सत्कर्म भवति। सत्कर्मणि व्यापृतः नरः सदाचारी भवति अतः सः जनानां प्रतिभाग् भवति। लोकप्रियतया सौ उच्चतरसोपाने अधिष्ठितः भवति। पुरुषः भूमिं कीर्तिं यशः लक्ष्मीं मुख्यतः प्रार्थयति। परमेते सर्वे सत्यं समनुवर्तन्ते। तं विना न किञ्चित् सत्कर्मानुष्ठितं याति उक्तं च सत्यहीना वृथा पूजा सत्यहीनो वृथा जयः सत्यहीनं तपोव्यर्थम् ऊषरे वपनं यथा। अतः सर्वाः उपनिषदः सर्ववेदाः स्मृतिग्रन्थाः नीतिशास्त्राणि पुराणानि धर्मसूत्राणि सत्यस्य महिमाकीर्तनेन मुखराः भवन्ति सदा सर्वदा। प्राचीने भारतवर्षे गुरुकुलेषु समावर्तन उत्सवेषु प्राचार्यैः छात्रेभ्य एवम् उपदेशाः प्रदीयन्ते। सत्यं वद धर्मं चर स्वार्थया प्रवचनाभ्यां मा प्रमद। गुरुकुला आगत्य प्राक्तन युगे छात्रा धर्मेण कार्यकुशलाः भवन्ति स्म। फलत देशस्य समृद्धि अधिकतरा आसीत्। राजानः सत्येन राज्यं परिपालितवन्तः। इदं त्वासीत् रामराज्यस्य मूलमन्त्रं। सत्यरक्षा रामचन्द्रस्य आसीत् परमकर्तव्यम्। अतः तस्य राज्ये प्रजाः सुखेन आसन्। धर्म धारयति प्रजाः इति कथनात् प्रजा संरक्षणाय धर्मस्य महत्त्वम् अधिकम् अस्ति। धर्मसत्येन हि प्रतिष्ठितः भवति। छलेन धर्मः न संस्थाप्यते। मिथ्यावचनस्य स्थानं धर्मकार्येषु न वर्तते। सत्यपि छलस्य स्थानं नास्ति। न व्याजेन चरेद्धर्मम् इति अपि निगदितमस्ति शास्त्रेषु इति अत्र भवन्तः सर्वे जानन्ति। नासि सभा यत्र न सन्ति वृद्धाः न ते वृद्धा येन वदन्ति धर्मम्। नाशो धर्मः यत्र न सत्यमस्ति न तत्सत्यम् यच्छलेन अभ्युपेतम्। सत्यस्य उद्घाटनम् अतीव कष्टकरं व्यापारम्। अद्य यत् सत्यरूपेण प्रतिष्ठितं स्वतत् अप्रमाणितं भवति। फलेन मिथ्यारूपेण प्रतिभाति। अतः कथ्यते धर्मस्य तत्त्वं निहितं गुहायां महाजनः येन गतः स पन्था। तस्मात् हेतः सत्यस्य स्वरूपम् एतदपि कथ्यते यत् तदेव सत्यं यत् संसारस्य कल्याणकारी भवति। सत्यासत्यनिर्णयप्रसङ्गे शास्त्रेषु निगदितम् अतीव सुन्दरभावेन न तत्त्ववचनं सत्यं
न तत्त्ववचनं मृषा यद्भूतहितमत्यन्तं तत्सत्यम् इति कथ्यते। जनहितकरकार्यं तु धर्मः, धर्म एव सत्यं, पूर्वाकाशे सूर्योदय एव सूर्यस्य धर्मः, शीतलता जलस्य धर्मः, अनेन एव प्रकारेण प्रकृतिः भूतेन धर्मः संस्थापितः भवति, तेनैव सत्यमपि प्रतिष्ठितं भवति, सत्येन संसारयं सृष्टः भवति, पालित अपि भवति। सत्यं हि परमार्थं वेदान्तेषु सत्यासत्यम् उद्घाट्यते, ब्रह्म सत्यं जगत् मिथ्या, जीव ब्रह्मैव नापर, सत्यमेव जयते इति शं। हरि ओम्।